संस्कृत संभाषण वर्ग सर्वे बालक बालिका अभिनंदन कुरु। अद्य संस्कृत संभाषणं संस्कृत परिचय द्वे बालक बालिका अभ्यासं कुर्मः। अत्र आगच्छतु देवांशः बालिका रचना आगच्छतु शीघ्रम्। अत्र तिष्ठतु संस्कृत संभाषणं कृतः। भवतः नाम किम्? मम नाम देवांश। भवत्याः नाम किम्? मम नाम रचना। भवतः कस्य कक्षायां पठामि? अहं नवकक्षायां पठामि। भवत्याः कस्य कक्षायां पठामि? भवत्याः हस्तः तिष्ठतु। भवत्याः कस्य कक्षायां पठामि? अहं नवकक्षायां पठामि। भवतः पितुः नाम किम्? मम पितुः नाम देवाशीष विश्वास। भवत्याः पितुः नाम किम्? मम पितुः नाम श्री राजेश। भवतः मातुः नाम किम्? मम मातुः नाम रिंकी विश्वास। भवत्याः मातुः नाम किम्? मम मातुः नाम श्री पिंकी। भवतः कस्य विद्यालये पठामि? मम विद्यालयस्य नाम सरस्वती शिशु मंदिर सुभाषनगर अस्ति। भवत्याः विद्यालयस्य नाम किम्? मम विद्यालयस्य नाम सरस्वती शिशु मंदिर सुभाषनगर अस्ति। भवतः गृहं कुत्र? मम गृहं डिग्मा अस्ति। भवत्याः गृहं किम्? मम गृहं तुर्रापानी अस्ति। भवतः भ्राता नाम किम्? मम भ्राता नाम अभिषेक अस्ति। भवत्याः भ्राता नाम किम्? मम भ्राता नाम देवांश। भवतः भगिनी नाम किम्? मम भगिनी नाम विद्या। भवत्याः भगिनी नाम किम्? मम भगिनी नाम अनुष्का। भवतः पितामह नाम किम्? मम पितामह नाम श्री नित्यानंद विश्वास। भवत्याः पितामह नाम किम्? मम पितामह नाम श्री रतन अस्ति। भवतः पितामही नाम किम्? मम पितामही नाम श्रीमती विभारानी विश्वास अस्ति। भवत्याः पितामही नाम किम्? मम पितामही नाम श्री शिवानी अस्ति। अहम् एका छात्रा अस्ति। धन्यवाद।